ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಇಂದು ಬ್ರಹ್ಮಯೋಗದ ಶ್ರಾವಣ ಸೋಮವಾರ ಇದು ತುಂಬಾ ಶಕ್ತಿಶಾಲಿ ಸೋಮವಾರ ಮತ್ತು ಇವತ್ತು ನಾವು ಶ್ರೀ ಶಿವದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಅರುಣಾಚಲಾಷ್ಟಕ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಪ್ರಾತಃ ಕಾಲದಲ್ಲಿ ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಹಾಗೂ ಸಾಯಂಕಾಲದ ಸಮಯದಲ್ಲಿ ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ದುಷ್ಟಶಕ್ತಿಗಳ ನಾಶವಾಗುತ್ತದೆ ವಿಷಭಯ ದೂರವಾಗುತ್ತದೆ ಆಪತ್ತುಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ದೇಹಕ್ಕೂ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಪಾಪನಾಶವಾಗುತ್ತದೆ ದುಃಖಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ ಸುಖ ಸಮೃದ್ಧಿ ದೊರೆಯುತ್ತದೆ ಹಾಗೂ ಮಾಡುವ ಎಲ್ಲಾ ಕೆಲಸದಲ್ಲೂ ಗೆಲುವು ಸಿಗುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಸರಿಯಾಗಿ ಹಸಿವು ಆಗದಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ನಿಮಗೂ ಈ ಸಮಸ್ಯೆ ಇದ್ದರೆ ಬೆಳಿಗ್ಗೆ ತಿಂಡಿ ತಿನ್ನುವ ಮೊದಲು ಈ ಒಂದು ಹಣ್ಣನ್ನು ತಿನ್ನಿ ತಿಂಡಿ ತಿನ್ನುವ ಅರ್ಧ ಗಂಟೆಯ ಮೊದಲು ಒಂದು ಕಿತ್ತಳೆ ಹಣ್ಣನ್ನು ತಿನ್ನಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಹಸಿವಾಗದೇ ಇರುವ ಸಮಸ್ಯೆ ದೂರವಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ನಮೋ ಅರುಣಾಚಲ ಸ್ವಾಮಿ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् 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 रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल, शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां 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 स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां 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 स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां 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 स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् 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 रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानाम् स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां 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 स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानाम् स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां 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 स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिलभक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि रक्षयाखिल भक्तानां स्मरणादरुणाचलम् शिक्षयाखिल देवारि भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम्